ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 81तमः पाठः अथवा 81 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं तत्र व्याख्यागतं त्रिजवत्क्रोष्टुः इति सूत्रस्थं विचारं पठितवन्तः। तत्र त्रिजवत् इत्यत्र वतिप्रत्ययः तेन तुल्यं क्रिया चेत् तेन तुल्यं क्रिया चेद्वतिः इति समग्रं सूत्रम् इत्थं भवति। तेन सूत्रेण अत्र वतिप्रत्ययः भवति इति अस्माभिः पठितम्। अत्र अनुवृत्त्यादिकं सर्वम् अस्माभिः चिन्तितं। तत्र सूत्रस्य अर्थः कृतः क्रोष्टुः त्रिजन्तेन तुल्यं वर्तते। तत्र असम्बुद्धिः सर्वनामस्थानसंज्ञकः प्रत्ययः यदा परतः भवति तदा एव तस्य अर्थः कृतः यत् क्रोष्टुशब्दस्य स्थाने क्रोष्टृशब्दः प्रयोक्तव्यः इत्यर्थः। क्रोष्टु इति उकारान्तस्य शब्दस्य स्थाने क्रोष्टृ इति शब्दः प्रयोक्तव्यः भवति इति सरलीकृत्य सूत्रार्थः अस्माकं कृते उक्तः। अस्मिन्नेव सन्दर्भे अस्माभिः स्थानेन्तरतमः इत्यत्र कृतं यत् चतुर्विधम् आन्तर्यं भवति तदपि अत्र अस्माभिः स्मृतं। किञ्च तत्र अर्थकृत आन्तर्यवशात् प्रकृते कृशधातोः त्रिजन्तः यः शृगालार्थे वर्तते शब्दः स एव क्रोष्टु इति उकारान्तस्य स्थाने भवति असम्बुद्धौ सर्वनामस्थाने परतः इति सूत्रस्य उदाहरणम् अस्माभिः दृष्टम्। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं ऋतोङि सर्वनामस्थानयोः इति। ङौ सर्वनामस्थाने च परे ऋदन्तस्य अङ्गस्य गुणः स्यात् इति तस्य अर्थः दृष्टः। एवञ्च तत्र त्रिजवद्भावात् परं क्रोष्टृ इति शब्दः यः ऋकारान्तः अस्माभिः दृष्टः तस्मात् सुप्रत्यये परतः एतेन सूत्रेण गुणः प्राप्तः। नाम क्रोष्टृशब्दस्य यः ऋवर्णः वर्तते तस्य ऋवर्णस्य स्थाने अर् इति गुणः प्राप्तः। सः तु गुणः अत्र नापेक्षितः इति कृत्वा तत्र तस्य बाधकं सूत्रम् अग्रे अस्माभिः पठितं ऋदुषणस्फुरदंसोनेः साञ्च। तेन उक्तं ऋदन्तानाम् उषनसादीनाञ्च अनङ् स्यात् असम्बुद्धौ सौ परेण। असम्बुद्धिः सुः अर्थात् सम्बुद्धिभिन्नः सुप्रत्ययः यदा परतः भवति तदा इति तस्य अर्थः अस्माभिः दृष्टः। ततः तत्र स्थितिः अस्माभिः प्राप्ता क्रोष्टन् स इति। क्रोष्टन् स इत्यत्र टकारोत्तरवर्तिनः अकारस्य उपधाभूतस्य दीर्घार्थम् अग्रे सूत्रम् अस्माभिः आरब्धं। तत्र अप्तृन्तृचस्वसृनप्तृनेष्टृतोष्टृक्षत्रिहोतृपतृरास्तॄणाम् इति तस्य सूत्रस्य पदच्छेदः दृष्टः। तस्य सूत्रस्य अर्थोऽपि दृष्टः। अनुवृत्त्यादिविचारं विधाय सर्वविधमपि ततः तस्य अर्थं वयं दृष्टवन्तः। तत्र अवादिनाम् उपधायाः दीर्घः स्यात् असम्बुद्धौ सर्वनामस्थाने परे इति अर्थः सूत्रस्य अस्माभिः दृष्टः। एतेनैव
क्रोष्टन्स इत्यवस्थायां दीर्घः भवति, उपधादीर्घः भवति। क्रोष्टान्स तदनन्तरं सलोपः नलोपः इत्यादिकं कृत्वा क्रोष्ट इति रूपम् अस्माभिः अग्रे साधयिष्यते। परन्तु प्रकृते सैद्धान्तिकी काचित् चर्चा अस्माभिः आरब्धा। तत्र उक्तं मूले नप्त्रादिग्रहणं व्युत्पत्तिपक्षे नियमार्थं, नाम सूत्रे उणादिनिष्पन्नाः नप्त्रादयः ये वर्तन्ते तेषामत्र ग्रहणं कृतं वर्तते। तद्ग्रहणं कुतः वर्तते इति चेत् व्युत्पत्तिपक्षे, नाम उणादिनिष्पन्नानि यानि भवन्ति शब्दस्वरूपाणि तेषां व्युत्पत्तिपक्षोऽपि वर्तते, अव्युत्पत्तिपक्षोऽपि वर्तते इति वयम् इदुदुपधस्य च प्रत्ययस्य इत्यतः आरभ्य शृण्वन्तः स्मः। गतपाठेऽपि श्रुतं। तर्हि व्युत्पत्तिपक्षे नियमार्थं भवति कः च सः नियमः इति चेत् तत्र तन्नाम तत्र मूले एव उक्तम् उणादिनिष्पन्नानां तृन्तृदन्तानां संज्ञाशब्दानां चेद्भवति तर्हि नप्त्रादिनामेव, नाम सूत्रे ये गृहीताः वर्तन्ते तत्र नप्त्रादयः तेषामेव भवति। तर्हि अन्ये ये उणादिनिष्पन्नाः वर्तन्ते भ्रातृ पितृभ्रातृमातृ इत्यादयः तेषां तु उपधादीर्घः न भवति इति अष्टाध्याय्यस्थे सूत्रे नप्त्रादिग्रहणेन ज्ञापितं सूत्रकारेण इति एतावान् विषयः अस्माभिः गते पाठे चर्चितः। अस्मिन् एव सन्दर्भे अवशिष्टः विचारः अस्माभिः अत्र कर्तव्यः वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः अस्माभिः इत्थं पठिता औणादिकेषु नप्त्रादिसप्तानामेव तृन्तृदन्तानां दीर्घः इति नियमेन तदितरेषां, नाम तेभ्यः इतरे ये वर्तन्ते तेषां तदितरेषां तत्र मातृभ्रात्रादीनां न दीर्घः इति भावः, तेषां दीर्घः न भवति इति एषा पङ्क्तिः अस्माभिः व्याख्यायाः गतपाठस्य अन्ते दृष्टा। अयञ्च अस्माकं क्रमे तत्र 81तमः पाठः सम्पन्नः। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे 82तमः पाठः अथवा 82तः पाठः तत्र भवति आरब्धः। सः च एवम् तस्मिन् पाठे अस्माभिः अग्रिमा पङ्क्तिः अत्र व्याख्यायाः पठ्यते। कथयति अग्रे न च प्रशास्त्रशब्दः औणादिको न भवति इति भ्रमितव्यम्। एवं किल, तत्र नप्त्रादिषु प्रशास्त्रशब्दः अपि पठितः वर्तते खलु। सः प्रशास्त्रशब्दः औणादिकः न भवति इति न भ्रमितव्यम्। यतः नप्तृनेष्टृ त्वष्टृ होतृ पोतृ भ्रातृ जामातृ मातृ पितृदुहितृ इत्येतेषु तत्र प्रशास्त्रशब्दः न दृश्यते। परन्तु तथापि सः औणादिकः न भवति इति न भ्रमितव्यं। कुतः कथयति तस्यापि संज्ञाशब्दस्य, नाम संज्ञाशब्दः सः अपि स्वीक्रियते। अत्र कीदृशः संज्ञाशब्दः स्वीकर्तव्यः इति गतपाठे अस्माभिः चर्चितमासीत्। कथयति तस्यापि संज्ञाशब्दस्य शंसिक्षदादिगणप्रविष्टत्वेन, नाम तत्र त्रीणि सूत्राणि खलु अस्माभिः पठितानि पूर्वं, पश्यन्तु तृन्तृचौ शंसिक्षदादिभ्यः संज्ञायां चानिटौ इति, एवं किल। ततः तत्र बहुलमन्यत्रापि इत्यपि दृष्टं, पुनः नप्तृनेष्टृ इति सूत्रं तु दृष्टमेव, समीचीनं। तर्हि तत्र उक्तं तथापि संज्ञाशब्दस्य शंसिक्षदादिगणप्रविष्टत्वेन औणादिकत्वात् इति, नाम तस्य शंसिक्षदादिगणे अन्तर्भावः क्रियते, नाम क्षदादिगणे सः शब्दः तत्र अन्तर्भाव्यते। अतः अस्यापि प्रशास्त्रशब्दस्यापि तत्र औणादिकत्वं सम्पन्नं भवति। अतः तद्विषये अपि एषः नियमः उपस्थितः भवति,
नप्त्रादीनां दीर्घः चेत् तर्हि तृन्तृजन्तानामेव न तु अन्येषामपि उणादिनिष्पन्नानां व्युत्पत्तिपक्षे अयं नियमः यः स्वीकृतः सः अत्र अस्माभिः अवगन्तव्यः। समीचीनं। कथयति अग्रे अत्र मूले नाम कौमुद्याः मूले इति भावः। व्युत्पत्तिपक्षे इत्युक्त्वा मूले उक्तं खलु नप्त्रादीनां ग्रहणं व्युत्पत्तिपक्षे इत्युक्त्वा अव्युत्पत्तिपक्षे नप्त्रादिसप्तानां तर्हि मूले व्युत्पत्तिपक्षे नाम अस्याः पङ्क्तेः अवगमनात् पूर्वं किञ्चिदत्र वदामि। व्युत्पत्तिपक्षीया चर्चा कृता। तर्हि उणादयः अव्युत्पन्नानि प्रातिपदिकानि इत्यपि खलु उच्यन्ते, एवं किल? इमानि अव्युत्पन्नानि अपि भवन्ति इत्यपि पक्षः वर्तते। तदा अव्युत्पत्तिपक्षः अपि वर्तते एव खलु। तर्हि अव्युत्पत्तिपक्षे का गतिः, तत्र कः सिद्धान्तः आश्रयणीयः? तत्र अव्युत्पत्तिपक्षः यदि आश्रीयेत तर्हि किं नप्त्रादिग्रहणम् अष्टाध्याय्याः सूत्रे चारितार्थ्यं भजते वा? अव्युत्पत्तिपक्षे अपि तेषां पाठस्य अपेक्षा अस्ति वा इति चेत् तद्विषये अग्रे उच्यमानं वर्तते। कथयति अत्र मूले व्युत्पत्तिपक्षे इत्युक्त्वा अव्युत्पत्तिपक्षे नप्त्रादिसप्तानां तृन्तृजन्तत्वाभावात् अप्राप्तौ नप्त्रादिग्रहणम् अर्थवत् इति। नाम यदि अव्युत्पत्तिपक्षः आश्रीयते केषां नप्त्रादीनां तर्हि तु तेषां तृन्तृजन्तत्वमेव नास्ति वा न वा? तर्हि तत्र प्रकृतिप्रत्ययकल्पनैव नास्ति, एवं किल? अतः तत्र अव्युत्पत्तिपक्षे नप्त्रादीनां सप्तानां सूत्रे नाम अष्टाध्यायीस्थसूत्रे तृन्तृजन्तत्वाभावात् नाम तेषां तृणन्तत्वं तृजन्तत्वं न भवति, अव्युत्पत्तिपक्षः वर्तते खलु। अतः तत्र प्रकृतिप्रत्ययविभागः एव न सम्भवति। कथयति अप्राप्तौ कस्याम् अप्राप्तौ? उपधायाः दीर्घत्वस्य अप्राप्तौ सत्याम्। अप्तृन् एतावदेव यदि सूत्रम् अप्तृन् तृच एतावदेव यदि सूत्रं क्रियते तर्हि तावता एतेषां नप्त्रादीनां तु दीर्घः नैव खलु भविष्यति। अतः अव्युत्पत्तिपक्षे तेषां तृणन्तत्वं तृजन्तत्वं वा च नास्ति। तत्र प्रकृतिप्रत्ययविभागः एव नास्ति। प्रकृतिप्रत्ययविभागः एव यदि नास्ति तर्हि तत्र अप्तृन् तृच एतावता सूत्रेण उपधायाः दीर्घस्य अप्राप्तिः भवति। अतः अव्युत्पत्तिपक्षे अपि नप्त्रादीनां ग्रहणम् अष्टाध्यायीस्थे सूत्रे अर्थवत् भवति, तस्य प्रयोजनं भवति। नप्त्रादिग्रहणम् अर्थवत् इति कथयति। व्युत्पत्तिपक्षे तु नियमार्थम्, अव्युत्पत्तिपक्षे विधानार्थम्। व्युत्पत्तिपक्षे नियमः कृतः एव। नाम उणादिनिष्पन्नानां चेत् तृन्तृजन्तानाम् उपधः दीर्घः तर्हि एतेषामेव नप्त्रादीनां ये सूत्रे सप्त परिगणिताः तेषामेव नान्येषाम्, एवं खलु। अव्युत्पत्तिपक्षे तु प्राप्तिरेव न भवति, यतः तृणन्तत्वं तृजन्तत्वं तेषां नास्ति इति कृत्वा सूत्रे पाठसामर्थ्यात् तेषाम् उपधः दीर्घः भवति इति। व्युत्पत्तिपक्षे अपि नप्त्रादीनां ग्रहणस्य प्रयोजनम् अस्ति, अव्युत्पत्तिपक्षे अपि नप्त्रादीनां ग्रहणस्य नितान्तं प्रयोजनमस्ति इति अत्र उक्तं भवति। समीचीनम्। ततः कथयति तदितरपितृमात्रादिशब्दानां तु औणादिकानाम् अव्युत्पन्नतया तृन्तृजन्तत्वाभावादेव न दीर्घ इति सूचितम्, एवं खलु। नाम तर्हि नप्त्रादयः अव्युत्पत्तिपक्षोऽपि स्वीकृतश्चेत् तर्हि नप्त्रादयः एव अव्युत्पन्नाः वा? मातृपितृभ्रातृ इत्यादयः न सन्ति वा?
इति चेत् सन्ति, अव्युत्पत्तिपक्षे तेऽपि सन्ति। तर्हि ते अव्युत्पन्नाः वर्तन्ते। ते न तृजन्ताः न च तृण्णन्ताः, अथ तृण्णन्ततृजन्तत्वाभावादेव दीर्घः न भवति अव्युत्पत्तिपक्षे अपि इति सूचितम् इति नप्त्रादिग्रहणेन पक्षद्वये अपि सूत्रकारेण व्यवस्था कृता वर्तते, व्युत्पत्तिपक्षे अपि अव्युत्पत्तिपक्षे अपि इति भावः। समीचीनम् इति कश्चन विशेषः उक्तः। अधुना अन्ये केचन विशेषाः उच्यमानाः वर्तन्ते। कथयति नन्वेवं सति उद्गात्रशब्दस्यापि समुज्ञाशब्दस्य शंसिक्षदादित्वेन औणादिकत्वात् तस्य च नप्त्रादिसप्तसु अनन्तर्भावात् कथं दीर्घः? एषः पक्षः सम्यक् अवगन्तव्यः। तदर्थं किञ्चिदादौ वदामि सारल्याय। तत्र अस्माभिः एकः शब्दः श्रूयते उद्गात्र, तस्य रूपाणि कथं भवन्ति? उद्गाता, उद्गातारौ, उद्गातारः, उद्गातारम्, उद्गातारौ। परन्तु सः उणादिषु अपि निष्पन्नः न दृश्यते। तृन्तृचौ शंसिक्षदादिभ्यः इति नप्तृनेष्ट्रि इत्यादिषु अपि तस्य अन्तर्भावः नास्ति। न च अप्तृन्तृच इति अष्टाध्यायीस्थसूत्रे उद्गात्रशब्दः पठितः वर्तते वा न वा? उद्गातारौ, उद्गातारः इत्यादयः प्रयोगाः तु श्रूयन्ते, उपधा दीर्घयुक्ताः एव। तत्र विप्रतिपत्तिः अथवा पूर्वपक्षः अत्र उपस्थाप्यमानः वर्तते। एवं सति उद्गात्रशब्दस्य संज्ञाशब्दस्य शंसिक्षदादित्वेन औणादिकत्वात्, एवं खलु, नाम शंसिक्षदादित्वेन औणादिकत्वम्, आमां तस्य औणादिषु एव तस्य अन्तर्भावः अस्ति। सत्यं सत्यम्, औणादिषु तु अन्तर्भावः अस्ति, अष्टाध्यायीसूत्रे नास्ति इति कथयति। औणादिकत्वात् तस्य च नप्त्रादिसप्तसु अनन्तर्भावात्, आमां यत्र क्व सः न वर्तते, अष्टाध्याय्याः सूत्रे न वर्तते सः शब्दः। उणादिषु तु शंसिक्षदादिषु तस्य अन्तर्भावः मन्यते, सम्यक्। परन्तु तत्र नियमः कः? नप्त्रादीनाम् एव दीर्घः उणादिनिष्पन्नानाम्, अन्येषां न। भ्रातृ यथा मातृभ्रातृ इत्यादयः अत्र न दृश्यन्ते, सूत्रे न दृश्यन्ते, तद्वत् सूत्रे उद्गात्रशब्दः अपि न दृश्यते। उद्गात्रशब्दः अत्र यदि न दृश्यते तर्हि यः नियमः अधुनैव अस्माभिः उक्तः, यत् मात्रादयः ये शब्दाः वर्तन्ते, मातृभ्रातृ इत्यादयः ये शब्दाः वर्तन्ते, ये सूत्रे न दृश्यन्ते, तेषां दीर्घो न भवति। परन्तु नप्त्रादीनामेव दीर्घः भवति, एवं खलु? तर्हि सूत्रे उद्गात्रशब्दः न पठितः, तस्य दीर्घः कथं स्यात्? तस्यापि ह्रस्वरूपाणि एव स्युः, नाम उपधा ह्रस्वयुक्तान्येव रूपाणि स्युः। उद्गाता, उद्गातरौ, उद्गातरः, उद्गातरम्, उद्गातरौ इत्यादीनि प्रथमाद्विवचने बहुवचने, द्वितीया एकवचने द्विवचने च अनिष्टानि रूपाणि स्युः, एवं खलु? तदेव आक्षिप्यते। कथं दीर्घः इत्यतः आह इति चेत् सत्यं भवता सम्यक् आक्षिप्तम्, अपि च सम्यक् च भवता तत्र चिन्तितं। परन्तु अत्र अस्ति कश्चन विशिष्टः विचारः, सिद्धान्तः। अत्र प्रकारान्तरेण दीर्घं साधयेम इत्यतः आह किमाह? उद्गात्रशब्दस्येति, मूले पश्यन्तु, उद्गात्रशब्दस्य तु भवत्येव इति। नाम उद्गात्रशब्दः यः वर्तते तस्य तु उपधायाः दीर्घः भवत्येव। कथं भवति? किं कारणं तत्र? तत्र कारणम् उक्तं, पश्यन्तु, मूले पश्यन्तु, आदौ मूलमेव दृष्ट्वा गच्छामः। समर्थसूत्रे, अर्थात् समर्थः पदविधिः इति सूत्रे उद्गातारः इति भाष्यप्रयोगात्, समर्थः पदविधिः इति सूत्रे भाष्यकारेण उद्गातारः इति प्रयोगः कृतः वर्तते। अतः ऋषिप्रयोगसामर्थ्यादेव अत्र अस्माभिः उपधा दीर्घः अवगन्तव्यः, ज्ञातव्यः।
समीचीनम्। अतः प्रकृते तत्र उद्गातारः उद्गातृशब्दस्य उपधादीर्घः भाष्यप्रयोगसामर्थ्यात् प्रतिपाद्यते। अधुना व्याख्यानम् आगच्छन्तु। मूले सिद्धान्तः एतावानेव, व्याख्याने केचन विषयाः इतोपि उक्ताः वर्तन्ते, पश्यामः। कथयति अणुलतृचौ इति सूत्रस्थभाष्ये तु अप्तृ इत्येवास्तु अप्तृ एतावदेव सूत्रं भवतु। तृन्तृचोर्ग्रहणं नास्तीति प्रपञ्चितम्। तृन्तृचोः तु ग्रहणं तत्र न कर्तव्यम् इत्येव तत्र उक्तं। कुतः कथयति तृन् इति एवमेवम् इति प्रपञ्चितं, नाम इति तत्र सिद्धान्तितं वर्तते। अग्रे कथयति तृन् इति भाष्ये तु तृन्विधौ ऋत्विक्षु चानुपसर्गस्य इति वक्तव्यम्। होता पोता अनुपसर्गस्य किं प्रशास्ता प्रतिहर्ता औणादिकतृजन्त एव अयं नयते स्त्रिन् वक्तव्यः शुक्च नेष्टा द्विषेर्देवतायां त्रिन् वक्तव्यः अकारश्चोपधायाः निट्तुं च त्वष्टा क्षदेश्च युक्ते त्रिन् वक्तव्यः क्षत्ता इत्येवं होतृ पोतृ नेष्टृ तोष्टृ क्षतृ शब्दाः तृन्नन्ताः व्युत्पादिताः। तन्मते तु तेषां पञ्चानामिह ग्रहणं प्रपञ्चार्थम् इति। नप्तृप्रशास्त्रिग्रहणमेव उक्तनियमार्थम् इत्यन्यत्र विस्तरः। नाम अस्मिन् सूत्रे नप्तृप्रशास्त्रि इति शब्दद्वयं यद् वर्तते तयोः ग्रहणम् एव उक्तनियमार्थं, यद् मूले यः नियमः उक्तः तदर्थम् अत्र शब्दद्वयमेव, किं नप्तृप्रशास्त्र इति। अन्यशब्दाः प्रकारान्तरेणापि सिद्ध्यन्ति इत्यन्यत्र विस्तरः इति अन्यत्र विस्तरेण विषयः उक्तः वर्तते। सम्यक्। अपि च एतादृशं विवरणं, नाम एतस्य विवरणस्य इतोपि सूक्ष्मतया अस्माभिः तत्र अवगमनम् अथवा भाष्यकारदृष्ट्या अन्यथा सिद्धिः या प्रतिपादिता वर्तते तस्याः ग्रहणं महाभाष्यस्य ग्रन्थस्य दर्शनात् परमेव कर्तुं शक्यते। समीचीनम्। एवं किल। तदेव तत्र एतद् यद् उक्तं किल, नाम त्रिन्विधौ ऋत्विक्षु चानुपसर्गस्य इति वक्तव्यम् इति तत्र वचनम् उच्यते। ऋत्विक्षु अनुपसर्गस्य सति तत्र त्रिन् वक्तव्यः इति। होता पोता इत्यादीनि रूपाणि सिद्ध्यन्ति तस्मिन्नेव वचने। नाम ऋत्विक्षु चानुपसर्गस्य, तत्र उपसर्गस्य इति किं, प्रशास्ता प्रतिहर्ता, तत्र औणादिक त्रिच् प्रत्ययः उच्यते। अन्यानि त्रिन् प्रत्ययान्तत्वेन, इमानि च त्रिच् प्रत्ययान्तत्वेन। अग्रे नयते स्त्रिन् वक्तव्यः शुक्च, नी धातोः त्रिन् वक्तव्यः शुक्च, तत्र नेष्ठा इति रूपम् एवं प्रकारान्तरेण साधितं। द्विषेर्देवतायां त्रिन् वक्तव्यः इति च तत्र वचनान्तरं वर्तते। अकारश्चोपधायः अनिट्तुञ्च, उपधायः अकारः अनिट्तुञ्च तस्य वक्तव्यं, त्वष्टा इति रूपं सिद्धं भवति। एवमेव क्षत्ता इति एतस्य साधनाय क्षदेश्च युक्ते त्रिन् वक्तव्यः इति प्रकारान्तरेण क्षत्तारूपमपि तत्र साधितं वर्तते। एवं खलु। ततः कथयति इत्येवं होतृपोतृ नष्टृ त्वष्टृ क्षतृ शब्दाः तृन्नन्ताः व्युत्पादिताः। एते तृन्नन्ताः तत्र व्युत्पादिताः वर्तन्ते सर्वेपि। तृन्नन्तत्वेन तेषां ग्रहणम् अत्र कृतं वर्तते। तर्हि अप्तृन् इति तृन्नन्तत्वेनैव ग्रहणे सति तेषाम् उपधादीर्घः सिद्धः भवति खलु। अप्तृन् इति अप्तृ इति एतावदेव यदि सूत्रं क्रियते, अतः विषयः कुतः आरब्धः वर्तते भाष्ये, अप्तृ इत्येतावदेव भवतु इति। तेषां पञ्चानामिह ग्रहणं प्रपञ्चार्थम् इति। प्रयोजनं तु द्वयोः एव वर्तते इति तत्र प्रतिपादितं वर्तते। नप्तृ अपि च प्रशास्त्र इति। नप्तृप्रशास्त्रग्रहणमेव उक्तनियमार्थम् इति अन्यत्र विस्तरः इति। इत्येवं रीत्या अन्यत्र इतोपि विस्तरेण विषयः उक्तः वर्तते। एवञ्च इतोपि सूक्ष्मतया भाष्ये अस्य सूत्रस्य प्रकारान्तरेण प्रतिपादनं यत् कृतं वर्तते, अत्र केवलयोः
नप्तृशास्त्र इत्यनयोः द्वयोः पाठस्य प्रयोजनम् अस्ति इति यद् भाष्ये उक्तं वर्तते तदर्थं तु अस्माभिः भाष्यमेव प्रतीक्षणीयम् अथवा भाष्यमेव पठनीयं तदेव इतोपि स्पष्टतायै द्रष्टव्यं च। सम्यक्। अग्रे उक्तं नप्तृशास्त्रे एवमेवम् एतावान् अयं विचारः अत्र सम्पन्नः भवति। उद्गात्रशब्दविषये तु चिन्तनम् अस्माभिः कृतमेव। महाभाष्यप्रयोगसामर्थ्यादेव तत्र उद्गात्रशब्दस्यापि सिद्धिः जायते इति भावः। समीचीनं। ततः तत्र अग्रे किं कथयति व्याख्याता तत् पश्यन्तु। क्रोष्टेति अपि च मूले अपि पश्यन्तु क्रोष्टा इति रूपं साधितमस्ति खलु तद् कथयति अग्रे क्रोष्टन् स् इति स्थिते एकदेशविकृतस्य अनन्यतया तृजन्तत्वात् दीर्घः इति। एवं खलु क्रोष्टन् स् तत्र एकदेशः खलु विकृतः वर्तते कः ऋ इति ऋस्थाने एव अन् जातः वर्तते। अन्यः शब्दस्तु सर्वोऽपि क्रोष्टन् क्रोष्ट्र इति शब्दे ऋ इति वर्णं विहाय अन्यः भागः यः क्रोष्ट्रशब्दस्य आसीत् अथवा अस्ति सः तु तथैव सुरक्षितः स्थितः वर्तते खलु। तत्र तु नास्ति किल परिवर्तनम्। एवं किल। अतः तत्र तु एकः एव तस्य देशः विकृतः अस्ति इति कृत्वा एकदेशविकृतमनन्यवत् इति न्यायः अत्र उपस्थितः भवति। तृजन्तत्वेन एव अयं स्वीक्रियते। कः क्रोष्टन् इति शब्दः यः तत्र अनगादेशानन्तरम् अस्माभिः लब्धः वर्तते। अनगादेशश्च तत्र ऋदुषणस्फुरदंसोनेः साञ्च इत्यनेन अस्माभिः विहितः। समीचीनं। दीर्घः जातः का स्थितिः जाता क्रोष्टान्स् उपधः दीर्घः इत्युक्तं किल अप्तृन्तृच इत्यादिना सूत्रेण क्रोष्टान्स्। ततः कथेनास्ति हल्ङ्यायन सुलोपः हल्ङ्याभ्यो दीर्घात् सुतिस्य वृत्तं हल् इत्यनेन सूत्रेण सोर्लोपः भवति। ततः कथयति अग्रे न लोपः नकारस्य लोपः भवति। समीचीनम्। क्रोष्टा इति रूपम् अस्माकं सविधे तत्र उपलब्धं भवति। अग्रे कथयति किं कथयति पश्यन्तु। यद्यपि सर्वनामस्थाने च सम्बुद्धौ इत्येव अत्र दीर्घः सिद्ध्यति वा न वा। सखान् इत्यवस्थायां सखन् सु इत्यवस्थायां तत्र अस्माभिः सर्वनामस्थाने च सम्बुद्धौ इत्यनेन सूत्रेण उपधा दीर्घः खलु कृतः। तेनैव सूत्रेण प्रकृतेपि उपधा दीर्घः भवितुम् अर्हति खलु। तेनैव अत्रापि उपधा दीर्घः सिद्ध्यति खलु। कथयति तथापि परत्वात् अप्तृन् इत्येव दीर्घो न्याय्यः। तथा परत्वात् प्रकृते अप्तृन् ऋच इत्यनेन एव अत्र दीर्घः भवति इति न्याय्यः नाम तस्य एव अत्र विषयः वक्तुं युज्यते इति भावः। यतः सर्वनामस्थाने च सम्बुद्धौ इति सूत्रं सर्वत्र तत्र प्रवृत्तिं नार्हति यत्र अप्तृन् ऋच इति प्रवर्तते। समीचीनम्। अतः अत्र एतेनैव नाम अप्तृन् ऋच इत्यनेन एव सूत्रेण तत्र उपधा दीर्घः वक्तव्यः। अप्तृन् ऋच इत्यस्य सर्वनामस्थाने च सम्बुद्धौ इत्यस्य सूत्रस्य अपेक्षया वैलक्षण्यानि अथवा सार्थक्यानि तु अनुपदम् इतोपि भवन्तः स्पष्टीकरिष्यन्ति। समीचीनम्। ततः अग्रे किं कथयति इति पश्यामः।
द्विवचने कथयति क्रोष्टारौ, मूलेऽपि उक्तं क्रोष्टारौ, व्याख्याता कथयति क्रोष्टाराविति। तत्र कथयति क्रोष्टु औ इति स्थिते त्रिज्वद्भावे, क्रोष्टु औ इति स्थितिः भवति, तत्र त्रिज्वद्भावे सति क्रोष्टृ इति भवति खलु। ऋतोङि सर्वनामस्थानयोः इति गुणे अकारे नाम ऋवर्णस्य स्थाने गुणः भवति। स च रपरस्सन्, उरणं रपरः इति सूत्रद्वारा रपरस्सन् प्रवर्तते, अतः क्रोष्टर् औ तदेव कथयन्नस्ति रपरत्वे। कथयति अग्रे एकदेशविवृतस्य अनन्यतया त्रिजन्तत्वात् दीर्घे रूपम् इति। एवं खलु, क्रोष्टशब्दः त्रिजन्तः एव खलु, अतः एकदेशविवृतमनन्यवत् इति न्यायं पुरस्कृत्य गुणानन्तरमपि अयं त्रिजन्तवदेव न त्रिजन्तभिन्नः, अतः अत्रन्तृच इत्यादिना सूत्रेण उपधा दीर्घः। क्रोष्टार् औ, क्रोष्टर् इत्यत्र टकारोत्तरवर्ती यः अकारः तस्य दीर्घः खलु भवति। क्रोष्टार् औ मेलनेन क्रोष्टारौ इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे कथयति व्याख्याता एवं क्रोष्टारः, बहुवचने जस्, तस्य अवशिष्यते अस्, ऋतोङि सर्वनामस्थाने इत्यनेन गुणः। क्रोष्टर् अस्, अप्तृन्तृच इत्यादिना उपधा दीर्घः। क्रोष्टार् अस् मेलनेन क्रोष्टारस्, सस्य ऋत्वे विसर्गे सति क्रोष्टारः इति रूपं तत्र सिद्धं भवति। समीचीनम्। द्वितीयाविभक्तेः एकवचनस्य रूपं दत्तं तत्र क्रोष्टारं, मूले अपि अस्ति व्याख्यायामपि अस्ति। मूले बहुवचनस्य क्रोष्टारः इत्यपि अस्माभिः द्रष्टुं शक्यते। तत्रापि एवमेव अं प्रत्ययः परतः गुणः भवति, उपधा दीर्घश्च भवति। क्रोष्टार् अं क्रोष्टारम् इति रूपं सिद्धं भवति। एवमेव तत्र द्विवचने यथा प्रथमाविभक्तेः द्विवचने प्रयोगः साधितः तद्वत् प्रकृते अपि तत्र प्रथमाविभक्तेः द्वितीयाविभक्तेः द्विवचनस्य प्रयोगः अपि औट् इति प्रत्यये परतः समानरूपेण एव सिद्ध्यति, क्रोष्टारौ इति। सम्यक्। तत्र सम्बोधने पश्यन्तु, हे क्रोष्टो इति। आम्, एतावता एवमेवं तत्र द्वितीयाविभक्तेः बहुवचनस्य रूपं वक्ष्यते, ततः पूर्वं सम्बोधनस्य रूपं कथयन्नस्ति। कः व्याख्यातः? हे क्रोष्टो, यथा हे शम्भो इति रूपं साधितं खलु, तद्वत् तत्र कथयति असम्बुद्धौ इत्यनुवृत्तेः न त्रिज्वद्भावः इति। नाम त्रिज्वतक्रोष्टुः इत्यत्र असम्बुद्धौ सर्वनामस्थाने इति खलु उच्यते। अतः तत्र असम्बुद्धौ इति निषेधः उक्तः, अतः सम्बुद्धिसंज्ञके सुप्रत्यये परतः त्रिज्वतभावः न भवति। अतः क्रोष्टशब्दः उकारान्तत्वेन एव तत्र भवति, न तु ऋवर्णान्तत्वेन इति भावः। समीचीनम्। ततः तत्र तदेव गुणः भवति। गुणे सति तद् केन चसि च नैव ह्रस्वस्य गुणः। शम्भो सु एङ्ह्रस्वासम्बुद्धेः इत्यनेन सोर्लोपः क्षन्तव्यः। शम्भो इति न, क्रोष्टो सु एङ्ह्रस्वासम्बुद्धेः इत्यनेन सोर्लोपे सति हे क्रोष्टो इति रूपं भवति। हे गुरो, हे शम्भो इत्यादिवत्। अग्रे कथयति शसि शम्भुवद्रूपं, नाम शस् प्रत्ययः यदा परतः भवति तदा तत्र शम्भुवत् रूपं भवति इति। तत्र क्रोष्टून् इति रूपम् अस्ति, यथा शम्भून् गुरून् तद्वत् क्रोष्टून्, क्रोष्टु शस् एवं खलु। पूर्वसवर्णदीर्घः भवति खलु,
क्रोष्टूस् तस्मात् छसो नः पुंसि इत्यनेन सकारस्य नत्वं भवति, क्रोष्टून् इति रूपं भवति। अत्रापि अवधानं कुर्वन्तु, क्रोष्टुशब्दः त्रिज्वतभावं न प्राप्नोति, यतोहि तत्र सर्वनामस्थाने इत्येव उक्तं, सर्वनाम असम्बुद्धौ सर्वनामस्थाने परतः इत्येव उक्तम्। एवं किल? तत्र सर्वनामस्थानसंज्ञक भिन्नः यदि भवति तदा तु न भवति। नैव सर्वनाम एवमेवं सत्यं, सर्वनामस्थानसंज्ञातः भिन्नः कः? शसादिप्रत्ययः। एवं खलु, पञ्चानामेव सर्वनामस्थानसंज्ञा वर्तते, अतः कृत्वा। अतः अत्र उकारान्तत्वेन एव अयं शब्दः व्यवह्रियते। तर्हि एवम् एतावता अस्माभिः दृष्टं प्रथमा विभक्तिः, द्वितीया विभक्तेः एकवचनं द्विवचनं च। एषु तत्र क्रोष्टुशब्दः त्रिजन्तवत् भवति, नाम तस्य स्थाने क्रोष्टृ इति आदेशः भवति इति भावः। सम्यक्। विभक्तिद्वयं सम्पन्नम्। अग्रे कथयति, सर्वनामस्थाने इत्यनुवृत्तेः न त्रिजुतभावः। आम्, तत्तु उक्तं। नाम क्रोष्टून् इत्यत्र सर्वनामस्थाने, नाम त्रिजुतक्रोष्टु इत्यत्र सर्वनामस्थाने इत्यनुवर्तते, अतः सर्वनामस्थानसंज्ञकः भिन्नः प्रत्ययः यदा परतः भवति तदा त्रिजुतभावः न भवति इति अस्माभिः उक्तं सूक्ष्मतया। इदानीं तृतीया विभक्तेः उपक्रमः। तत्र कथयति व्याख्याता, क्रोष्टु आ इति स्थिते तृतीया विभक्ति भवति, उकारान्तः शब्दः एषः तुन् प्रत्ययान्तः वर्तते, ततः टा प्रत्ययः भवति, तस्य स्थाने आ इति आदेशः भवति। एवं खलु? तत्र साक्षात् त्रिजुवतक्रोष्टुः इत्यतः अग्रिममेव सूत्रम् इदानीं पठ्यमानं वर्तते। इतः परतः, नाम तृतीया विभक्तितः आरभ्य त्रिजुवतभावः अस्माभिः विकल्पेन कर्तव्यः वर्तते इत्यपि स्मर्तव्यम्। एवं खलु? नाम एकस्मिन् पक्षे उकारान्तः शब्दः भवति क्रोष्टु इति, अपरस्मिन् पक्षे त्रिजन्तः शब्दः भविष्यति क्रोष्टृ इति। परन्तु अजादिः विभक्तिः यत्र परतः वर्तते तत्रैव, न तु हलादिविभक्तिः यदा परतः भवति। हलादिविभक्तिः यदा परतः भवति तदा तु ऋकारान्तः एव अयं, क्षन्तव्यः, उकारान्तः एव अयं क्रोष्टु इति शब्दः प्रयोक्ष्यते इत्यपि तत्र स्मर्तव्यम्। समीचीनम्। ततः कथयति, सूत्रमस्ति अग्रे, किं? विभाषा तृतीयादिष्वचि इत्यस्ति। एवं खलु? सूत्रे विभाषा इति एकं पदं वर्तते, प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। ततः तृतीयादिषु इति द्वितीयं पदं भवति सप्तम्यन्तम्, अचि इति तृतीयं पदं भवति सप्तमी विभक्तेः एकवचनान्तमेव इदमपि भवति। सम्यक्। तत्र तृतीया आदिः येषान्ते तृतीयादयः, तेषु तृतीयादिषु अचि इति तु ज्ञायते एव, सप्तम्यन्तं वर्तते। प्रकृते त्रिजुवतक्रोष्टुः इत्यस्मात् सूत्रात् त्रिज्वत् इत्यनुवर्तते। त्रिज्वतक्रोष्टुः इति समग्रमपि अनुवर्तते। व्याख्याता तत्र कथयति पश्यन्तु, त्रिज्वतक्रोष्टुः इत्यनुवर्तते। अग्रे कथयति, अचि इति तृतीयादिविभक्तिविशेषणम्। अचि इति तृतीयादिविभक्तेः विशेषणं भवति। सम्यक्। तदादिविधिः इत्युच्यते अग्रे। अतः तत्र तदादिविधिः भवति, नाम तदन्तविधिः न भवति। अतः सप्तम्यन्तेन पदेन तत्र निर्देशः कृतः वर्तते। अतः यस्मिन् विधिस्तदादावल्ग्रहणे इति
नियमेन अथवा तदन्तविधिपरिभाषायाः अपवादपरिभाषया तदादिविधिः भवति। तदाह अतः सूत्रार्थं कथयति। किं कथयति पश्यन्तु। मूले व्याख्याता तत्र इङ्गितं करोति। अजादिष्विति मूले पश्यन्तु। अजादिषु तृतीयादिषु तृतीयादयः याः विभक्तयः वर्तन्ते तत्र ये प्रत्ययाः वर्तन्ते ताभ्यां भिस् इत्यादयः तेषु ये अजादयः प्रत्ययाः वर्तन्ते तेषु परतः क्रोष्टुर्वा तृजवत् इति। क्रोष्टुशब्दः यः भवति सः तृजवत् भवति, सः तृजवत् भावं लभते इति भावः। समीचीनम्। तत्र विकल्पेन तृजवद्भावं लभते। सम्यक् व्याख्याता कथयति। क्रोष्ट्रा मूले उदाहृतं खलु। क्रोष्ट्रा तृतीयाविभक्तेः एकवचनस्य रूपम् उदाहृतं वर्तते। क्रोष्ट्रा व्याख्याता कथयति। तृजवद्भावे क्रोष्ट्र आ इति स्थिते ऋकारस्य यणरेफः केन इको यणचि इत्यनेन यण भवति, स च रेफः भवति। रेफः यण अत्र भवति इति भावः। सम्यक्। अग्रे कथयति। एवं क्रोष्ट्रे इति एवं खलु। क्रोष्ट्रे इति प्रयोगः अपि एवं सिद्ध्यति इति भावः। सम्यक्। परन्तु तृतीयाविभक्तेः तत्र विकल्पेनापि खलु सिद्ध्यति। यतः तद् यद्यपि पश्चात् वक्ष्यति। पक्षे हलादौ च शम्भुवत् इति पश्चात् वक्ष्यति, परन्तु वयं यदि उभयपक्षीयाणि अपि रूपाणि स्वीकृत्य अग्रे गच्छन्तः भविष्यामः तर्हि स्पष्टता इतोपि भविष्यति। पक्षे अत्र नाम यत्र तृजवद्भावः न भवति तत्र क्रोष्टुना गुरुणा इतिवत् क्रोष्टुना इति रूपं भवति। टकारव्यवधानेन तत्र णत्वं न भवति। क्रोष्टुना इति। द्विवचने क्रोष्टुभ्यां तावदेव, यतः अजादिविभक्तिः परतः नास्ति। बहुवचने क्रोष्टुभिः तावदेव, यतः अजादिविभक्तिः परतः नास्ति। अतः विकल्पप्रसङ्गः अपि नास्ति, न च त्रिज्वद्भावप्रसङ्गः एव अपि अत्र अस्ति। अग्रे कथयति। त्रिज्वद्भावपक्षे तदेव कथयन्नस्ति। चतुर्थी विभक्तेः एकवचनस्य रूपं दत्तं खलु। क्रोष्ट्रे इति। क्रोष्ट्र ए त्रिज्वद्भावः विकल्पेन भवति। क्रोष्ट्र ए यण भवति। इको यणचित्तेन यण भवति। क्रोष्ट्र ए क्रोष्ट्रे इति रूपं तत्र सिद्धं भवति। ततः अग्रे कथयति। त्रिज्वद्भावपक्षे नाम यस्मिन् पक्षे त्रिज्वद्भावः न भवति तस्मिन् पक्षे, परन्तु द्विवचने किं रूपं भवति चतुर्थे द्विवचने तदेव क्रोष्टुभ्यः। व्याख्याता कथयति त्रिज्वद्भावपक्षे नाम त्रिज्वद्भावः न भवति यस्मिन् पक्षे तदा क्रोष्टुना क्रोष्टवे शम्भुवत् नाम क्रोष्टुना इति एकं रूपं, क्रोष्टवे इति च अपरं रूपं भवति। शम्भुवत् भवति। शम्भुना शम्भवे इतिवत्। एवं खलु। चतुर्थी विभक्तेः एकवचने ए ङे प्रत्ययः परतः भवति। घेन इति इत्यनेन गुणः भवति। क्रोष्टो ए अवादेशः यचो यवायावः इत्यनेन अवादेशः भवति। क्रोष्टव ए क्रोष्टवे इति रूपं तत्र सिद्धं भवति। ततः ङसिङसोः तृज्वत्वे इदानीं पश्यन्तु। चतुर्थी विभक्तिः अपि सिद्धा। पञ्चम्यां विभक्तौ तु अत्र अस्ति कश्चन विशेषः। सः विशेषः अधुना ज्ञातव्यः वर्तते। कथयति। ङसिङसोः तृज्वत्वे तत्र ङसि अर्थात् पञ्चमी विभक्तेः एकवचनं, ङस् अर्थात् षष्ठी विभक्तेः एकवचनं। विभक्तिद्वयमपि अजादित्वं भजते, अतः विकल्पेन त्रिज्वद्भावः भवत्येव। कथयति। त्रिज्वत्वे नाम त्रिज्वद्भावे सति
कथयति क्रोष्ट्र अस् इति स्थिते। का स्थितिः भवति? क्रोष्ट्र अस् इति। सम्यक्। उभयत्रापि स्थितिः समाना वर्तते। पञ्चमी द्विवचने तु क्लेशः नास्ति, यथा उकारान्तमेव तत्र रूपं भवति। क्रोष्टुभ्यां बहुवचने अपि क्लेशः नास्ति, भ्यस् प्रत्ययः भवति, उकारान्तः एव शब्दः तत्र भवति, क्रोष्टुभ्यः इति रूपं सिद्धं भवति। षष्ठीविभक्तेः एकवचने अपि क्लेशः इति नास्ति, परन्तु विशेषः अस्ति। अस्तु, तत्र कश्चन विशेषः, सः विशेषः अधुना उच्यमानः वर्तते, सूत्रं वर्तते ऋत् उत् इति। पूर्वं व्याख्यादिषु अन्तादिवचित्यादिषु इत्यादिसूत्रस्थव्याख्यादिषु इदं सूत्रम् अस्माभिः प्रसङ्गानुरोधेन स्मृतं, परन्तु ग्रन्थक्रमानुरोधेन तु अधुना इदं सूत्रम् अस्माभिः तत्र पठ्यमानं वर्तते। कथयति ऋत् उत्। आम्, सूत्रस्य पदच्छेदः ज्ञातव्यः। ऋतः इति प्रथमं पदं वर्तते। पञ्चमी विभक्तेः एकवचनम् अत्र भवति, नाम पञ्चमी विभक्तेः एकवचनान्तमिदं पदं भवति प्रथमं। द्वितीयम् उत्। उत् इति प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्, द्वे पदे आहत्य अस्मिन् सूत्रे वर्तेते। ततः सिंहसोश्च इति अग्रिमं सूत्रं भवति। तत्र नसिंहसोः नैव, नाम नसिंहसोश्च इत्यस्मात् सूत्रात् नसिंहसोः इत्यनुवर्तते। व्याख्याता कथयति एङः पदान्तादति नसिंहसोश्च इत्यतः अति इति नसिंहसोः इति च अनुवर्तते। एवं खलु, द्वाभ्यां सूत्राभ्याम् इदमिदम् अनुवर्तते इति भावः। अति इति एङः पदान्तादति इत्यतः नसिंहसोश्च इत्यतः नसिंहसोः इत्यनुवर्तते। ततः कथयति नसिंहसोः इति अवयवषष्ठी अतीत्यत्र अन्वेति। नसिंहसोः इति तत्र अवयवषष्ठी वर्तते, सा च अति, नाम एङः पदान्तादति इत्यतः अति यद् अनुवर्तते तत्र अन्वेति, तत्र तस्य सम्बन्धः वर्तते। सम्यक्। अग्रे कथयति अङ्गस्य इति अधिकृतं कथमेवं वदति? मम संशयः। अङ्गस्य इति अधिकारः अत्र कुतः आगतः? भवन्तः एव चिन्तयन्तु। अङ्गस्य इति सूत्रं क्व वर्तते? षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं वर्तते। किम्? अङ्गस्य। एवं किल? प्रकृते तु तत्र षष्ठाध्यायस्य प्रथमपादस्य 11-शततमं सूत्रमिदं वर्तते। तर्हि प्रकृते अङ्गस्य इति कुतः आगच्छेत्? अङ्गाधिकारस्तु चतुर्थपादस्य प्रथमासूत्रादारब्धः भवति वा न वा? अतः इदं परिष्करणीयमिति मे भाति। तदेव अधिकृतं कथम्? अधिकारसूत्रम् अत्र नास्ति अङ्गस्य, तत्तु अग्रे अस्ति। अतः व्याख्याता अत्र भ्रान्तः इति भाति। ऋत् इत्यनेन विशेष्यते। आम्, अङ्गमत्र आक्षेपात् लब्धुं शक्यं। प्रत्ययपरतः यः प्राक्तनं वर्तते तद् अङ्गं वर्तते, यथा एङ्ह्रस्वासम्बुद्धेः इत्यादिषु अस्माभिः पठितं तद्वत्। अन्यथा अङ्गाधिकारे अयं विषयः नास्ति। तदन्तविधिः, आम्, तदन्तविधिः एव वक्तव्यः यदि, तर्हि शब्दस्वरूपं तत्र विशेष्यत्वेन किमपि अध्याहार्यं। कीदृशं? ऋत्, ऋदन्तं शब्दस्वरूपम् इति अध्याहृत्य, शब्दस्वरूपम् अध्याहृत्य तदन्तविधिः अत्र कर्तव्यः। अङ्गस्य इति अधिकारस्तु अत्र नास्ति भोः। अतः अत्र तत्र भ्रान्तं व्याख्यात्रा इति स्पष्टम्। अग्रे कथयति तदाह ऋदन्तादित्यादिना मूले पश्यन्तु। ऋदन्तात् तत्र सन्धिवशात् अनुनासिकत्वं जातं वर्तते, तकारस्य स्थाने नकारः जातः वर्तते। एवं खलु?
ऋदन्तात् सिंहसोः अतिपरे ऋदन्तं यदङ्गं वर्तते अथवा ऋदन्तः यः शब्दः वर्तते ततः ङस् प्रत्ययः अथवा ङसि प्रत्ययः परतः भवति तस्यापि अकारः यदा परतः भवति ङसि प्रत्ययस्य अकारः ङस् प्रत्ययस्य च यः अकारः सः यदा परतः भवति परे अग्रे उक्तम् उकारः एकादेशः स्यात् एवं खलु तस्य ऋवर्णस्य स्थाने उकारः इत्याख्यः एकादेशः भवति व्याख्याता कथयति रपरत्वमिति मूले पश्यन्तु रपरत्वम् इत्युक्तम् तत्र कथयति ऋकारस्य अकारस्य च स्थाने प्राप्नुवतः उकारस्य ऋकारस्थानिकत्व अनपायादिति भावः इति एवं किल ऋकारस्य अकारस्य च स्थाने प्राप्नुवतः उकारस्य अतः ऋदन्तात् ङसिङसोः परे उकार एकादेश इत्युक्तम् एकः पूर्वपरयोः इत्यस्मिन् अधिकारे वर्तते ऋत् उत् इत्यपि अपि च अत्र अस्मिन् पुस्तके परिष्करणीयं मूले ऋत् इति तकारः हल् जातः वर्तते हल् नास्ति ऋता इति वर्तते ऋता उत् तत्र पञ्चम्यन्तं वर्तते शाकल्यलोपद्वारा विसर्गः न श्रूयमाणः वर्तते सम्यक् तर्हि ऋवर्णस्य स्थाने परतः ङसि प्रत्ययस्य यः अकारः ङस् प्रत्ययस्य च यः अकारः इत्यनयोः द्वयोः स्थाने तत्र अर् इति भवति इति भावः सम्यक् एवं किल तदेव कथयति ऋकारस्य अकारस्य स्थाने प्राप्नुवतः उकारस्य ऋकारस्य अकारस्य उभयोः स्थाने यः उकारादेशः अत्र ऋतुत् इत्यनेन विधीयमानः वर्तते ऋकारस्थानिकत्व अनपायात् सः ऋकारस्य न ऋकारः स्थानीयस्य सः ऋकारस्थानिकः ऋकारस्थानिकत्वं तस्य वर्तते कस्य उकारस्य अतः ऋकारस्थानित्वं तस्य वर्तते इति कृत्वा उः स्थाने यः अण् उः स्थाने नाम कस्य स्थाने ऋकारस्य स्थाने यः अण् सः उः स्थाने यः सः रपरस्सन् प्रवर्तेत इति भावः अतः रपरस्सन्नेव प्रवर्तते अतः ऋ नाम क्रोष्ट्र अस् इत्यवस्थायाम् उभयत्रापि नाम पञ्चम्यामपि षष्ठ्याम् अपि इत्यवस्थायां ऋ अ इत्यनयोः स्थाने उर् इति आदेशः भवति का स्थितिः जायते क्रोष्ट् उर् स क्रोष्टुर् स इति स्थितिः लब्धा वर्तते तत्र सकारस्य लोपः भविष्यति अग्रिमं सूत्रं पठिष्यते तदर्थं सकारस्य लोपानन्तरं रेफस्य विसर्गे सति क्रोष्टुः इति रूपं निर्मास्यते परन्तु ततः पूर्वं कांश्चन सैद्धान्तिकान् विचारान् तत्र कथयन्नस्ति व्याख्याता तान् पश्यामः कथयति किं कथयति पश्यन्तु उदिति तप्रकरणं द्विमात्रनिवृत्त्यर्थम् ऋत उत् इति खलु उक्तं तत्र उत् इत्यत्र यत् तपरकरणं कृतं वर्तते तत्र द्विमात्रिकस्य अथवा द्विमात्रायुक्तस्य दीर्घस्य ऊकारस्य तत्र प्रवर्तनं न स्यात् इत्येतदर्थम् अन्यथा मातूर् इति स्यात् वा न वा ह्रस्वः दीर्घमपि गृह्णीयात् ग्रहणकशास्त्रबलात् वा न वा अतः सः न स्यात् ह्रस्वः उकारः एव स्यात् तदर्थं तपरकरणं तत्र कृतं वर्तते इति भावः समीचीनम् अग्रे कथयति न च भाव्यमानः अण् सवर्णान् गृह्णाति इत्येव तन्निवृत्तिः सिद्ध्यति इति वाच्यम् एका परिभाषा अग्रे पठिष्यते परन्तु अत्र प्रसङ्गः आरब्धः एव वर्तते इति कृत्वा सम्यक्तया अत्र तस्य अवगमनं कर्तुं यतामहे नाम प्रकृते यावदवगमनम् अपेक्षितं तावदवगन्तुं यतामहे
कथयति न च भाव्यमानः अण् सवर्णान् न गृह्णाति इति तत्र उच्यते। नाम भाव्यमानः अण् यः भवति सः सवर्णान् न गृह्णाति। अत्र यः उकारः वर्तते सः भाव्यमानः अण् वर्तते। भाव्यमानः नाम जायमानः, विधीयमानः, क्रियमाणः। अण् यः भवति सः सवर्णान् न गृह्णाति, स्वसवर्णिनः न गृह्णाति इति। इत्येव तन्निवृत्तिः। तन्निवृत्तिः नाम कस्य निवृत्तिः? द्विमात्रोकारस्य निवृत्तिः। एतेन एव न्यायेन, एतया एव परिभाषया भवति तन्निवृत्तिः सिद्ध्यति इति वाच्यम्। अतः तपरकरणं कर्तव्यमिति अपेक्षितं नास्ति इति न वक्तव्यम्। कुतः? कथयति तस्य अनित्यत्वात् इह। नाम सः न्यायः तु अनित्यः। कः? भाव्यमानः अण् सवर्णान् न गृह्णाति इति न्यायस्तु अनित्यः। कथयति तस्य अनित्यत्वात् इह द्विमात्रप्राप्तौ। नाम सः अनित्यः, क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। अतः अत्र द्विमात्रस्य प्राप्तिः भवति। द्विमात्रप्राप्तौ द्वे मात्रे यस्य, सः द्विमात्रः, सः कः? ऊकारः, तस्य प्राप्तौ तन्निवृत्त्यर्थत्वात्। तस्य अत्र नाम दीर्घस्य ऊकारस्य अत्र प्राप्तिः भवति, तस्य निवृत्तिः भवतु, तस्य प्रवृत्तिः न भवतु इत्येतदर्थं तत्र तपरकरणं कृतं। ह्रस्वस्य एव प्रवृत्तिः तत्र भवतु इत्येतदर्थं तपरकरणं तत्र कृतं वर्तते। सम्यक्। अग्रे कथयति तदनित्यत्वं तु कस्य तदनित्यत्वं, तस्य अनित्यत्वं। तस्य नाम कस्य अनित्यत्वं? भाव्यमानः अण् सवर्णान् गृह्णाति इत्येतस्य अनित्यत्वं तु अनेनैव तपरकरणेन ज्ञाप्यते इति। ऋतुः इत्यत्र यत् तपरकरणं कृतं वर्तते तेनैव ज्ञाप्यते तस्य अनित्यत्वं। तेन किं? नाम अनित्यत्वे सिद्धे अनित्यत्वेन किं साध्यते इति चेत् कथयति ततश्च यवलपरे यवलाः वा इति मकारस्य अनुनासिकाः एव भवन्ति। मकारस्य स्थाने अनुनासिकाः एव भवन्ति इति छोः इति सूत्रे कैयटः। भाव्यमानः अण् सवर्णान् न गृह्णाति एवं किल। ग्रहणशास्त्रप्रसङ्गः इति कृत्वा अत्र अण् तद् परेण अणकारेणैव गृह्यते। तत्र यवलाः अपि अन्तर्भवन्ति एवं खलु। अतः नाम यदा अयन्यायः अनित्यताम् अस्य न्यायस्य नाम भाव्यमानः अण् सवर्णान् न गृह्णाति इत्यस्य न्यायस्य अनित्यत्वं यदुच्यते तर्हि तत्र यवलपरे यवलाः वा इति मकारस्य अनुनासिकाः एव भवन्ति। अन्यथा मकारस्य सवर्णिनः ये अनुनासिकधर्मम् आदाय सवर्णिनः भवन्ति यङ् लङ् वङ् ते न भवेयुः मकारस्य स्थाने, यदि एतस्य न्यायस्य सर्वत्र नित्यता स्यात् इति छोः इति सूत्रे कैयटः। छोः षूडनुनासिके इत्यत्र सूत्रे कैयटेन एवम् उक्तं वर्तते। पुनः अत्र कश्चन विचारः। एते सर्वे विचाराः श्रोतव्याः भवद्भिः यथा सामर्थ्यं। यतोहि मूले यद्यपि एते नोक्ताः तथापि अत्र अस्माभिः यथा सामर्थ्यम् एतेषां श्रवणं कर्तव्यं वर्तते। यतोहि मूले यत् क्रोष्टुः इति रूपं यत् साधनीयं वर्तते, येन व्याजेन वयं मातुः, पितुः, भ्रातुः, उद्गातुः, स्वसुः, जामातुः इत्यादीनि रूपाणि यानि वयं साधयामः, नाम एकं क्रोष्टुः इति पदमत्र साधितं, तर्हि सर्वेषामपि ऋकारान्तशब्दानां पञ्चमी विभक्तेः एकवचने, षष्ठी विभक्तेः च एकवचने कः विशेषः, कथञ्च रूपाणि सिद्ध्यन्ति इति अयं विषयः सर्वोऽपि अस्माकं स्पष्टः भवति, तत्र स्पष्टता जायते। तस्मिन् सन्दर्भे केचन उद्ग्रन्थस्थाः विचाराः अत्र युक्ताः सन्ति। अत्र पाठकः किञ्चित् विषयम् अवगतवन्तः सन्ति, अतः अत्र एतान् विषयान् यदि कथयामि तर्हि तेषाम् अवगमनाय स्यात् इति कृत्वा व्याख्यात्रा ते विषयाः अत्र उक्ताः वर्तन्ते। एतान् विषयान् संस्मृत्य पुनः अग्रिमांश्च विषयान् अपि वयम् अत्र पठामः, स्मरामः इति
तद् अग्रिमपाठे सर्वं भविष्यति। अधुना तावत् अत्रैव अद्यतनपाठस्य उपसंहरणं क्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 82तमः पाठः अथवा 82तः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।